Dear children, good morning. Today we will write translation chapter number 3 आत्मश्रद्धायाः प्रभावः। आत्मश्रद्धायाः प्रभावः उसका ट्रांसलेशन होगा द इफेक्ट ऑफ सेल्फ कॉन्फिडेंस। फर्स्ट लाइन एकः बालकः आसीत् देयर वाज अ बॉय या तो वंस देयर वाज अ बॉय तस्य नाम एकलव्यः आसीत् हिज नेम वाज एकलव्य सः धनुर्विद्यां पठितुम् इच्छति स्म ही विश्ड टू लर्न आर्चरी। सेकेंड पैराग्राफ एकदा सः द्रोणाचार्यस्य समीपम् अगच्छत् वन्स ही वेंट टू नियर द्रोणाचार्य एंड सेड कॉमा गुरुदेव अहम अपि धनुर्धरः भवितुम् इच्छामि। I repeat this translation of paragraph number 2. Once he went to near Dronacharya and said, put comma and inverted comma, oh teacher exclamation mark, अहम अपि धनुर्धरः भवितुम् इच्छामि। उसका ट्रांसलेशन I also wish to become a skilled archer. Full stop. कृपया मां स्वीकुरु kindly accept me inverted comma complete here then put a full stop. Next आचार्यः प्रत्यवदत् the teacher replied comma and inverted comma अहम कौरवान् पांडवान् च पाठयामि। उसका ट्रांसलेशन I teach Kauravas and Pandavas. Full stop. अहम भवतः शिष्यरूपेण स्वीकारं कर्तुं न शक्नोमि। उसका ट्रांसलेशन लिखेंगे I cannot accept you as a student. Full stop. Inverted comma close to be continued. परंतु आचार्यं प्रति तस्य श्रद्धा शिथिला न अभवत्। ट्रांसलेशन but his faith towards his guru did not become less. I repeat again first and second paragraph. Now listen. एकः बालकः आसीत् once there was a boy तस्य नाम एकलव्यः आसीत् his name was एकलव्य full stop. सः धनुर्विद्या पठितुम् इच्छति स्म he wished to learn archery. Second paragraph एकदा सः द्रोणाचार्यस्य समीपम् अगच्छत् अवदत् च। ट्रांसलेशन लिखेंगे वंस ही वेंट टू नियर द्रोणाचार्य एंड सेड कॉमा एंड इन्वर्टेड कॉमा गुरुदेव अहमपि धनुर्धरः भवितुम् इच्छामि। ओ टीचर आई ऑल्सो विश टू बिकम अ स्किल्ड आर्चर। कृपया मां स्वीकुरु काइंडली एक्सेप्ट मी। फुल स्टॉप इन्वर्टेड कॉमा क्लोज। आचार्यः प्रत्यवदत् द टीचर रिप्लाइड कॉमा देन इन्वर्टेड कॉमा अहम कौरवान् पांडवान् च पाठयामि। आई टीच कौरवास एंड पांडवास। फुल स्टॉप। अहम भवतः शिष्यरूपेण स्वीकारं कर्तुं न शक्नोमि। I cannot accept you as my student या as a student. Full stop inverted comma close to be continued. परंतु आचार्यं प्रति तस्य श्रद्धा शिथिला न अभवत्. But his faith towards his guru did not become less. I repeat this line. But his faith towards his guru did not become less. Next paragraph. Now second paragraph. सः आचार्यस्य द्रोणस्य एकां मूर्तिम् अरचत्. He made a statue of Acharya Drona. सः प्रतिदिनं मूर्तिम् अनमत्. He used to bow down to the statue every day. He used to bow down to the statue every day. प्रातः आरभ्य सायंकाल पर्यन्तं
धनुर्विद्यायाः अभ्यासम् अकरोत्. He would practice archery from morning to evening. शनैः शनैः सः कुशलः धनुर्धरः अभवत्. Slowly, slowly he became a skilled archer. एकदा तस्मिन् वने गुरुद्रोणः पाण्डवैः कौरवैः च सह आगच्छत्. Once Gurudrona came to that forest with the Pandavas and Kauravas. एकः कुक्कुरः तान् दृष्ट्वा अभसत्. A dog started barking on seeing them. अर्जुनः धनुष्यम् उत्थापयति. Arjun picked up the bow. तदैव एकलव्यः बाणैः तस्य कुक्कुरस्य मुखम् असीव्यत्. At that instant, Eklavya stitched up the dog's mouth with arrows. I repeat again this third number paragraph translation. सः आचार्यस्य द्रोणस्य एकां मूर्तिम् अरचयत्. He made a statue of Acharya Drona. सः प्रतिदिनं मूर्तिम् अनमत्. He used to go down to the statue every day. Full stop. प्रातः आरभ्य सायंकालपर्यन्तं धनुर्विद्यायाः अभ्यासम् अकरोत्. He would practice archery from morning to evening. शनैः शनैः सः कुशलः धनुर्धरः अभवत्. Slowly, slowly he became a skilled archer. एकदा तस्मिन् वने गुरुद्रोणः पाण्डवैः कौरवैः च सह आगच्छत्. Once Gurudrona came to that forest with the Pandavas and Kauravas. एकः कुक्कुरः तान् दृष्ट्वा अभसत्. A dog started barking on seeing them. Full stop. अर्जुनः धनुष्यम् उत्थापयति स्म. Arjun picked up the bow. तदैव एकलव्यः बाणैः तस्य कुक्कुरस्य मुखम् असीव्यत्. At that instant, Eklavya stitched up the dog's mouth with arrows. एतत् दृष्ट्वा द्रोणाचार्य तत्र आगच्छत्. तं च अपृच्छत्. सेंटेंस था हमारा अगले पेज पर था कि द्रोणाचार्य एतत् दृष्ट्वा तत्र आगच्छत् तं च अपृच्छत्. हम लिखेंगे Seeing this, Dronacharya came there and asked him, कः तव आचार्यः? Who is your teacher? क्वेश्चन मार्क इन्वर्टेड कॉमा कंप्लीट इन्वर्टेड कॉमा हम लगाएंगे हूँ से जहाँ पर स्टार्ट हो रहा है हमारा क्वेश्चन वहाँ पर. जैसे कि हु इज़ योर टीचर, तो इस लाइन को हम इन्वर्टेड कॉमा लगाएंगे और यहाँ पर ही हम इन्वर्टेड कॉमा ख़त्म करेंगे. तदा सः द्रोणाचार्यं तां मूर्तिम् अदर्शयत्. Then he showed the statue to Dronacharya. एकलव्यः गुरुश्रद्धायाः स्वश्रद्धायाः च प्रतीकः अस्ति. एकलव्य is an example of faith in the teacher and self-confidence. एकलव्यः अस्मान् शिक्षयति. Eklavya teaches us.
स्वयं ज्योति स्वयं प्रज्ञा भवतु. Become your own light and desiring intelligence. Inverted comma close full stop. यदि अस्मासु आत्मश्रद्धा अस्ति तर्हि कापि सिद्धि दुर्लभा नास्ति. If we have self-confidence, then no achievement will be difficult to attain for us. Last line. अनन्तरम् आत्मश्रद्धयाः बलेन सः श्रेष्ठः धनुर्धरः अभवत्. Then he became the best archer on the strength of self-confidence. I repeat again this paragraph. एतत् द्रोणाचार्य एतत् दृष्ट्वा तत्र आगच्छत् तं च अपृच्छत्. इसका ट्रांसलेशन हम लिखेंगे. Seeing this, Dronacharya came there and asked him, comma and inverted comma, कः तव आचार्यः, who is your teacher, question mark inverted comma close. तदा सः द्रोणाचार्यं तां मूर्तिम् अदर्शयत्. Then he showed the statue to Dronacharya. एकलव्यः गुरुश्रद्धायाः स्वश्रद्धायाः च प्रतीकः अस्ति. एकलव्या is an example of faith in the teacher and self-confidence. एकलव्यः अस्मान् शिक्षयति. एकलव्या teaches us. Inverted comma. स्वयं ज्योतिः स्वयं प्रज्ञाः भवतु. Become your own light and desiring intelligence. Full stop inverted comma close. यदि अस्मासु आत्मश्रद्धा अस्ति तर्हि कापि सिद्धि दुर्लभा नास्ति. If we have self-confidence, then no achievement will be difficult to attain for us. Last line. अनन्तरम् आत्मश्रद्धयाः बलेन सः श्रेष्ठः धनुर्धरः अभवत्. Then he became the best archer on the strength of self-confidence. Now children, you all are write this translation after hear me. आप लोग पूरा ट्रांसलेशन मेरा सुनने के बाद इंग्लिश में लिखोगे विथ संस्कृत. one line Sanskrit, after then one line English. Okay, the whole chapter we will complete with English and Sanskrit. After then we will write our exercise, glossary and pronunciation word. Students, glossary हम लिखेंगे 3 times and pronunciation word जो एक्सरसाइज में क्वेश्चन नंबर 1 में जो दिए वर्ड है वो सारे वर्ड भी हम कितनी बार लिखेंगे 3 टाइम्स. उसके बाद हम इसके क्वेश्चन आंसर लिखेंगे.